నారాయణీయం దశకం 29. ఉద్గచ్యతస్తవ కరాదమృతం హరత్సు దైత్యేషు తాన శరణానను నీయదేవాన్ సద్యస్థిరోదద్దిత దేవ భవత్ప్రభావాద్ ఉద్యత్స్వం యూథ్య కలహాదితిజా బభూవుః శ్యామాం రుచాపి వయసాపి తనుం తదానీం ప్రాప్తోసి తుంగకుచమండలభంగురాం త్వం पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलः प्रतिययुत्स्वदधुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामि त्यारूढरागविवसानभिया च तोमून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधा कलशमेघदत्सुत्सात्वं दृष्टे दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेवदैत्या लीलाविलासगतिभिः समुदासा समदाः ससुदां ताम् अस्मास्त्वियं प्रणयिनीत्य सुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्या स्वर्भानुमर्दपरितिपीतसुधं यलाविः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेतमोचति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमतमालिमुखाञ्जगन्धा शक्रो जघानबलिजम्भमावलान् सपाकान् शुष्काद्रदुष्करवदेन मुचौ च लूने फेनेन नारगिरा न्यरुणोरणं त्वं योषावपुर्दनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीदभिमतं त्वमथोत्तिरोधाः आरामसीमनि च कन्दुका घातलीला लोलायमाननयनां कमनीं मनोज्ञां त्वामेष वीक्ष विगलद्वसनां मनोभू वेगादनङ्गरिपुरङ्गसमालिलिङ्गा भूयोऽपि विद्रुतवतीमुपधाव्य देवो वीर्यप्रमोक्षविकसत्परमार्धबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमवत्वात निकेतनाथ स्वामिये शरणमय्यप्पा नारायण अखिल गुरो भगवन् नमस्ते।